जय माता दी। श्री आदित्य हृदय स्तोत्र। सबसे पहले विनियोग के लिए एक जल, आचमन का एक जल छोड़ेंगे, बोलेंगे ओम अश्य आदित्य हृदय स्तोत्र आगस्त ऋषि अनुष्टुप छंदः आदित्य हृदय भूतो भगवान ब्रह्मदेवता निरस्ताशेष विघ्नतया ब्रह्मा विद्या सिद्ध्यो सर्वत्र जय सिद्ध्यो च विनियोग। एक चम्मच जल छोड़ेंगे। उसके बाद कर ऋष्यादिनास ओम आगस्त ऋषि नमः शीर्षि अनुष्टुप छंदे नमः मुखे आदित्य हृदय भूत ब्रह्मदेवताय नमः हृदयम् ओम बीजाय नमः गुह्यो रश्मिमन्ते शक्ते नमः पाद्यो ओम तत्सवितुरत्यादि गायत्री किलकाय नमः नाभो करन्यासः ओम रश्मिमन्ते अंगुष्ठभ्यां नमः ओम समुदन्ते तर्जनाभ्यां नमः ओम देवासुर नमस्कृताय मध्यमाभ्यां नमः ओम विवस्वते नामिकाभ्यां नमः ओम भास्कराय कनिष्काभ्यां नमः ओम भुवनेश्वराय करतलकरपष्टभ्यां नमः हृदयाङ्गिनाशः ओम रश्मिमन्ते हृदयाय नमः ओम समुदन्ते शीर्षे स्वाहा ओम देवासुर नमस्कृताय शिखाय वषट ओम विवस्वते कवचाय हुं ओम भास्कराय नेत्राय वषट ओम भुवनेश्वराय अस्त्राय फट्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ततो युद्धपरीक्षान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दुष्टं टायुद्धाय समुपस्थितं देवतश्च समागम्य दुष्टम्याभगतोरणम् उपगम्याबविद्रामगस्त्यो भगवान् सदा राम राम महाबाहो शृणु गुह्यां सनातनम् येन सर्वानरेण वत्स समरे विजयस्यसे आदित्यं हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्ष्मं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुवर्धनमुत्तमं रश्मिमन्तं समुदन्तं देवासुरनमस्कृतं पूज्यस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको रोष तेजस्वी रश्मिभावनो एष देवासुरगणालोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णु च शिवः स्कन्दः प्रजापति महेन्द्रो धनदो कालो यमः सोमो ह्रापां पतिः पितरो वसवः साध्याय अश्विनो मरुतो मनु वायुरिं प्रजा प्राणा ऋतुर्कर्ता प्रभाकर आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् स्वर्णसदस्यो भानुर्हिरण्यरेता दिवाकरौ हरिदस्यो सहर्षार्चि सप्त सप्तिर्मरीचमान् तिमिरो मन्थनः शम्भुस्त्वष्टा मार्तण्डको अशुमान् हिरण्यगर्भो शशिरस्तपनो अहस्करो रवि अग्निगर्भो अदितिपुत्रौ शङ्खौ शिशिरनाशनौ व्योमनाथस्तमो भेदी ऋग्यजुषामपारगौ घनवृष्टिरपां मित्रौ विन्दवितिपलवङ्गमः आतपी मण्डले मृत्यु पिङ्गलः सर्वतापनौ कविर्विश्वो महातेजा रक्तः सर्वभवो भद्रवः नक्षत्रगृहताराणामधिपो विश्वभावनौ तेजसामपि तेजस्वी द्वादशात्मन्नमोऽसु ते। नमः पूर्वाय गिर्ये पश्चिमाद्राय नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो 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 सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽसु ते ब्रह्मोषान्युच्यतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामिकराभाय हर्ये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशत्तेष वे भूतं त्वमेव सृजति प्रभु पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठितौ एषु चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभु एनमाप्तेषु कृष्येषु कान्तारेषु भयेषु च कीर्तयन पुरुषः कश्चिन्नावसीदति राघव पूज्यशुवेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्र गुणितं जपत्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततोऽगस्त्यो जगाम सो यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोकभवत्तदा धारयामासो सुप्रीतो राघवो प्रयतात्मवान्। आदित्यं प्रेक्ष्यं जपद्वेदं परमं हर्षमवाप्नुवात्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता व्रतस्तस्य वधेऽभवत्। अथ रविरवदिनिरीक्ष्यं रामं मुदितमना परमं प्रहर्ष्यमाण निशिचरपतिसंशयो विधित्वा सुरगणमध्यगतो वचस्वरति। श्रीवाल्मीकि रामायणे युद्धकाण्डे आगस्त्य प्रोक्तमादित्यहृदयस्तोत्रं। हरि ओं तस्य हरि ओं तस्य सूर्याय प्रियन्तां नमः।